ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावाह तामावाह जातवेदो लक्ष्मीः मनपगामिनीं यस्यां हिरण्यं विन्धेयं घामस्वं पुरुषानहम् ॐ अश्वपूर्वामृतमद्यां हस्तिवादप्रबोधिनीं श्रियं देवीमुपाह्वाय श्रीर्मादेवी शुश्रुतां कंसोऽस्मितां हिरण्यप्राकारमारद्भ्राञ्ज्वालन्ति दृक्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेहो बह्वाय श्रियम् चन्द्रं प्रवासां यशसा ज्वलन्ते श्रियं लोके देवजुष्टामुदारां तावद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्नश्यतां नश्यन्ते वृन्दे आदित्यवर्णो तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य बलानि तमसानुधन्तु मायान्तरायच्च आबाह्या लक्ष्मीः उपैतु मां अन्धे सकः कीर्तिच्च मणिना सह प्रादुर्भूतेऽस्मि राष्ट्रेऽस्मि निर्णोधमे ददातु मे श्रुतिपासमालां ज्येष्ठमालक्ष्मीर्नशाम्यहम् अभूतिमा समृद्धिं च सर्वां निर्णोध मे गृहात् गन्धद्वारां दूरादर्शां नित्यभूष्टां करिषिणीम् ईश्वरीहं सर्वभूतानां तामेहो बह्वाय श्री